अश्वमेधः अथ संवत्सरे पूर्णे तस्मिन् प्राप्ते तुरंगमे सरैवाश्चोत्तरे तीरे राज्ञो यज्ञोऽभ्यवर्तत ऋष्यशृङ्गं पुरस्कृत्य कर्म चक्रुर्द्विजर्षभाः अश्वमेधे महायज्ञे राज्ञोऽस्य सुमहात्मनः कर्म कुर्वन्ति विधिवद्याजका वेदपारगाः यथाविधि यथा न्यायं परिक्रामन्ति शास्त्रतः प्रवर्ग्यं शास्त्रतः कृत्वा तदैवोपसदं द्विजाः चक्रुश्च विधिवत्सर्वमधिकं कर्म शास्त्रतः अभिपूज्य तदा हृष्टाः सर्वे चक्रुर्यथाविधि प्रातः सवनपूर्वाणि कर्माणि मुनिपुङ्गवाः ऐन्द्रश्च विधिवद्दत्तो राजा चाभिष्टुतोऽङ्गः माद्यन्दिनं च सवनं प्रावर्तत यथाक्रमम् तृतीयसवनं चैव राज्ञोऽस्य सुमहात्मनः चक्रुस्ते शास्त्रतो दृष्ट्वा तदा ब्राह्मणपुङ्गवाः न चाहुतमभूत्तत्र स्खलितं वापि किञ्चन दृश्यते ब्रह्मवत्सर्वं क्षेमयुक्तं हि चक्रिरे न तेष्वहसु श्रान्तो वा क्षुदितो वापि दृश्यते नाविद्वान् ब्राह्मणस्तत्र नासतानुचरस्तथा ब्राह्मणा भुञ्जते नित्यं नाधवन्तश्च भुञ्जते तापसा भुञ्जते चापि श्रमणा भुञ्जते तथा वृद्धाश्च व्याधिताश्चैव स्त्रियो बालास्तथैव च अनिशं भुञ्जमानानां न तृप्तिरुपलभ्यते दीयतामन्नं वासांसि विविधानि च इति संचोदितास्तत्र तदा चक्रुरनेकशः अन्नकूटाश्च बहवो दृश्यन्ते पर्वतोपमाः दिवसे दिवसे तत्र सिद्धस्य विधिवत्तदा नानादेशादनुप्राप्ताः पुरुषाः स्त्रीगणास्तथा अन्नपानैः सुविहितास्तस्मिन् यज्ञे महात्मनः अन्नं हि विधिवत् स्वादु प्रशंसन्ति द्विजर्षभाः अहो तृप्ताः स्म भद्रं त इति शुश्राव राघवः स्वलङ्कृताश्च पुरुषा ब्राह्मणान् पर्यवेशयन् उपासते च तानन्ये सुमृष्टमणिकुण्डलाः कर्मान्तरे तदा विप्रा हेतुवादान् बहूनपि प्राहुः स्म वाग्मिनो धीराः परस्पर जिगीषया दिवसे दिवसे तत्र संस्तरे कुशलद्विजाः सर्वकर्माणि चक्रुस्ते यथाशास्त्रं प्रचोदिताः नाषडङ्गविदत्रासीन्नाव्रतो नाबहुश्रुतः सदस्यस्तस्य वैराग्न्यो नावादकुशलद्विजाः प्राप्ते यूपोच्छ्रये तस्मिन् षड्बैल्वाः कादिरास्तथा तावन्तो बिल्वसहिताः पर्णिनश्च तदा परे श्लेष्मातकमयस्त्वोको देवदारुमयस्तथा द्वावेव विहितौ तत्र बाहुव्यस्तपरिग्रहौ कारिताः सर्व एवैते शास्त्रज्ञैर्यज्ञकोविदैः शोभार्थं तस्य यज्ञस्य काञ्चनालङ्कृताभवन् एकविंशतियुपास्ते एकविंशत्यरत्नयः वासोभिरेकविंशद्भिरेकैकं समलङ्कृताः विन्यस्ता विधिवत्सर्वे शिल्पिभिः सुकृता दृढाः अष्टाश्रयः सर्व एव श्लक्ष्णरूपसमन्विताः आच्छादितास्ते वासोभिः पुष्पैर्गन्धैश्च भूषिताः सप्तर्षयो दीप्तिमन्तो विराजन्ते यथा दिवि इष्टकाश्च यथा न्यायं कारिताश्च प्रमाणतः चितोऽग्निर्ब्राह्मणैस्तत्र कुशलैः सुलभकर्मणि स चित्यो राजसिंहस्य सञ्चितः कुशलैर्द्विजैः गरुडो रुक्मपक्षो वै त्रिगुणोऽष्टादशात्मकः नियुक्तास्तत्र पशवस्तत्तदुद्दिश्य दैवतं पुरगाः पक्षिणश्चैव यथा शास्त्रं प्रचोदिताः सामित्रे तु हयस्तत्र तदा जलचराश्च ये ऋत्विग्भिः सर्वमेवैतन्नियुक्तं शास्त्रतस्तदा पशूनां 300 तत्र यूपेषु नियतं तथा अश्वरत्नोत्तमं तस्य राज्ञो दशरथस्य कौसल्या तं हयं तत्र परिचर्य समन्ततः कृपाणैर्विशशासैनं त्रिभिः परमया मुदा पतत्रिना तदा सार्धं सुस्थितेन च चेतसा अवसद्रजनीमेकां कौसल्या धर्मकाम्यया होताद्वर्यस्ततोद्गाता हस्तेन समयोजयन् महिष्या परिवृत्या च वावातां च तदा परं पतत्रिनस्तस्य वपामुद्धृत्य नियतेन्द्रियः ऋत्विक्परमसम्पन्नः श्रपयामास शास्त्रतः धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः यदा कालं यदा न्यायं निर्नुदन् पापमात्मनः हयस्य यानि चाङ्गानि तानि सर्वाणि ब्राह्मणाः अग्नौ प्रास्यन्ति विधिवत्समन्त्राः षोडशर्त्विजः प्लक्षशाकासु यज्ञानामन्येषां क्रियते हविः अश्वमेधस्य चौकस्य वैत्सो भागयिष्यते त्रयोऽश्वमेधः संख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टोममहस्तस्य प्रथमं परिकल्पितम् उक्त्यं द्वितीयं संख्यातमतिरात्रं ततोत्तरं कारितास्तत्र बहवो विहिताः शास्त्रदर्शनात् ज्योतिष्टोमायुषी चैवमतिरात्रौ च निर्मितौ अभिजिद्विश्वजिच्चैवमप्तोर्यामो महाक्रतुः प्राचीं होत्रे ददौ राजा दिशं स्वकुलवर्धनः अध्वर्यवे प्रतीचिं तु ब्रह्मणे दक्षिणां दिशम् उद्गात्रे च ततोदीचीं दक्षिणिषा विनिर्मिता अश्वमेधे महायज्ञे स्वयंभूविहिते पुरा क्रतुन् समाप्य तु तदा न्यायतः पुरुषर्षभः ऋत्विग्भ्यो हि ददौ राजा धरां तां कुलवर्धनः ऋत्विजस्त्वब्रुवन् सर्वे राजानं गतकल्मषं भवानेव महीं कृत्स्नामेको रक्षितुमर्हति न भूम्या कार्यमस्माकं न हि शक्ताः स्म पालने रताः स्वाध्यायकरणे वयं नित्यं हि भूमिपा निष्क्रयं किञ्चिदेवेह प्रयच्छतु भवानिति मणिरत्नं सुवर्णं वा गावो यद्वा समुद्यतं तत्प्रयच्छ नरश्रेष्ठ धरण्या न प्रयोजनम् एवमुक्तो नरपतिर्ब्राह्मणैर्वेदपारगैः गवां शतसहस्राणि दश तेभ्यो ददौ नृपः 10 कोटि सुवर्णस्य रजतस्य चतुर्गुणम्।
ऋत्विजस्तु ततः सर्वे प्रददुः सहिता वसु ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते ततस्ते न्यायतः कृत्वा प्रविभागं द्विजोत्तमाः सुप्रीतमनसः सर्वे प्रत्युचुर्मुदिता ब्रुसं ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः जाम्बूनदं कोटिशतं ब्राह्मणेभ्यो ददौ तदा दरिद्राय द्विजायात हस्ताभरणमुत्तमं कस्मैचिद्याचमानाय ददौ राघवनन्दनः ततः प्रीतेषु नृपतिर्द्विजेषु द्विजवत्सलः प्रणाममकरोत्तेषां हर्षपर्याकुलेक्षणः तस्यासिषोत विविधा ब्राह्मणैः समुदीरिताः उदारस्य नृवीरस्य धरण्यां प्रणतस्य च ततः प्रीतमना राजा प्राप्य यज्ञमनुत्तमं पापापहं स्वर्णयनं दुष्करं पार्थिवर्षभैः ततोऽब्रवीदृश्य शृङ्गं राजा दशरथस्तदा कुलस्य वर्धनं त्वं तु कर्तुमर्हसि सुव्रत तदेति च स राजानमुवाच द्विजसत्तमः भविष्यन्ति सुता राजंश्चत्वारस्ते कुलोद्वहाः इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 14 सर्गः।